सुप्रभातं स्वागतं शुभस्वागतं सर्वेभ्यः छात्रेभ्यः। अद्य वयं दशम्यां कक्षायां व्याकरणांशं पठन्तः स्मः। अद्यतनव्याकरणांशः अस्ति वाच्यं। ह्यः यद्यपि अस्माभिः वाच्यस्य विषये पठितम् अस्ति, तथापि विशदरूपेण अद्य इतोपि किञ्चित् स्पष्टरूपेण पठिष्यामः। Welcome to online classes, my dear students. In today's class, we are going to discuss the grammar point Vachyam in detail. Yesterday, there was an introduction of Vachyam, and today we are going to discuss the same within the detail. प्रथमं तावत् अस्माभिः वाच्यं त्रिप्रकारकं भवति। कर्तृवाच्यं, कर्मवाच्यं, भाववाच्यं. So you should know now clearly about कर्तृवाच्यं and कर्मवाच्यं. एतदेव कर्तरि प्रयोगः कर्मणि प्रयोगः इत्यपि कथ्यते। प्रयोगः अथवा वाच्यं. फर्स्ट कर्तृवाच्यं पश्यामः। कर्तृवाच्ये त्रीणि पदानि भवन्ति. Let us take त्रीणि पदानि भवन्ति, तानि एवं स्वीकुर्मः वयं। कर्ता, कर्म, क्रिया. त्रीणि पदानि पश्यन्तु. कर्तृपदं, कर्मपदं, क्रियापदम् इति त्रीणि पदानि भवन्ति. यत्किमपि वाक्यं भवतु, तत्र भवद्भिः त्रीणि पदानि स्पष्टतया द्रष्टव्यानि. कर्तृपदम् एतत्तु कर्तृवाच्यम् अस्ति. क नाम कर्तृवाच्यं, ख नाम कर्मवाच्यं. प्लीज कीप इट aside. Let us discuss about the कर्तृवाच्यं. बालकः पाठं पठति इत्यत्र कर्तृवाच्ये बालकः कर्ता, पाठम् इति कर्म, पठति इति क्रियापदं भवति. सर्वदा बालकः प्रथमा विभक्तौ भवति कर्तृपदं, कर्मपदं सर्वदा द्वितीया विभक्तौ भवति. पाठम् इति द्वितीया विभक्तौ, क्रियापदं यदस्ति तत् सर्वदा कर्तृपदाधारितं भवति. यथा वयं जानीमः, यदि क्रियापदं सर्वदा कर्तृपदाधारितं भवति. क्रियापदं कर्तृपद. यथा बालकः एकवचने अस्ति चेत् पठति इति एकवचने भवति. बालकः प्रथमपुरुषे अस्ति चेत् पठति इति प्रथमपुरुषे भवति. यदि त्वम् इति मध्यमपुरुषे कर्ता भविष्यति, क्रियापदमपि पठसि इति मध्यमपुरुषे भवति. यदि कर्तृपदम् उत्तमपुरुषे अहम् इति भवति, तर्हि क्रियापदं पठामि इति भवति. This is very very important. You have to know this. Is it clear? छात्राः स्पष्टमस्ति वा? Have you understood this? कर्ता, कर्म, क्रिया. Yes, sir. Yes. Now let us learn different things. बालकः इति प्रथमपुरुषे अस्ति खलु. What we are doing? Always we are learning only with the akaranta shabda. But in the exam, if it comes in the ikaranta, ukaranta, you will be facing the problems. First, you must learn that balakah patam patati. In place of balaka, kavi is there. What it will become? Kavihi patam patati. Ukarante गुरुः पाठं पठति. ऋकारान्ते किं भवति?
पिता पिता पाठं पठति इति। स्त्रीलिंगे लता पाठं पठति। इकारांत स्त्रीलिंगे प्रीतिः पाठं पठति। ईकारांत स्त्रीलिंगे पार्वती पाठं पठति। उकारांत स्त्रीलिंगे वधू पाठं पठति। ऋकारांत स्त्रीलिंगे माता पाठं पठति इति भवति। नपुंसकलिंगे किं भवति? फलं पतति इति भवति। वस्तु पतति। उकारांत नपुंसकलिंगे वस्तु शब्दः अस्ति। वस्तु वस्तूनि वस्तूनि। एतत् अतिरिच्य युष्मत् शब्दे त्वं युवां यूयम् इति भवति। अस्मत् शब्दे अहम् आवां वयम् इति भवति। यत्किमपि भवतु कर्तृपदं सर्वदा प्रथमा विभक्तौ एव भवति। There are 7 vibhaktis, but karta in the kartruvacha always will be there in prathama vibhakti only. Whereas karma padam sarvada द्वितीया विभक्तौ भवति। यथा पाठः पुल्लिंगे अस्ति, पाठम् इति द्विवचनं। लता अस्ति चेत् लतां, कथा कथां, बालकः गुरुं पश्यति इति सर्वत्र द्वितीया विभक्तौ भवति। Here the confusion is that because you always see the napumsakalinga phalam phale phalani, balakah phalam khadati, balakena phalam khadyate, phalam is there. You feel that there is no change. But when it is in pullinga or strilinga, you will find the difference. Yata balakah phalam patham patati, balakena pathah patyate. Balakah katham patati, balakena katha paठ्यते इति भवति। अत्र सर्वत्र पठति इति क्रियापदं केवलं कर्तृपदाधारितं भवति। एतत्तु स्पष्टतया जानन्तु। यदि तदेव पश्यामः बालकेन पाठः पठ्यते इत्यत्र बालकेन, so you should not think that balakena is there. कर्तृपदं कर्मवाच्ये तृतीया विभक्तौ भवति. In passive, the kartrupadam will be there in tritiya vibhakti. Then karma pada will be there in prathama vibhakti. So what is very important? Knowing the shabdas prathama, dvitiya and tritiya is very, very important to learn the vachyam. तदर्थम अहम प्रथमं तावत् सर्वेषां शब्दानां आदिम विभक्ति त्रय रूपं वदामि। यथा रामः रामौ रामाः, रामं रामौ रामान्, रामेण रामाभ्यां रामैः इति अकारान्त पुल्लिंगे। हरिः हरि हरयः, हरिं हरि हरिन्, हरिणा हरिभ्यां हरिभिः इति इकारान्त पुल्लिंगे। गुरुः गुरु गुरवः, गुरुं गुरु गुरून्, गुरुणा गुरुभ्यां गुरुभिः इति उकारान्त पुल्लिंगे। पिता पितरौ पितरः, पितरं पितरौ पितॄन्, पित्रा पितृभ्यां पितृभिः इति ऋकारान्त पुल्लिंगे। अनन्तरं स्त्रीलिंगे लता लते लताः, लतां लते लताः, लतया लताभ्यां लताभिः इति आकारान्त स्त्रीलिंगे। मतिः मति मतयः, मतिं मति मतीः, मत्या मतिभ्यां मतिभिः इति इकारान्त स्त्रीलिंगे। नदी नद्यौ नद्यः, नदीं नद्यौ नदीः, नद्या नदीभ्यां नदीभिः इति स्त्रीलिंगे इकारान्त स्त्रीलिंगे। अनन्तरं ऋकारान्त स्त्रीलिंगे भवति माता मातरौ मातरः, मातरं मातरौ मातृः, मात्रा मातृभ्यां मातृभिः इति स्त्रीलिंगे। नपुंसकलिंगे किं भवति? नपुंसकलिंगे फलं फले फलानि, फलं फले फलानि, फलेन फलाभ्यां फलैः इति, फलेन फलाभ्यां फलैः इति भवति।
एवं अस्मत् शब्दे अहम आवाम वयम माम्मा आवाम्नौ अस्मान् नः अस्मत् शब्दे अहम आवाम वयम माम्मा आवाम्नौ अस्मान्नः इति द्वितीया विभक्ति मया आवाभ्याम अस्माभिः इति तृतीया विभक्ति युष्मत् शब्दे त्वं युवाम यूयम त्वां त्वा युवां वाम युष्मान् वः त्वया युवाभ्याम युष्माभिः तत् शब्दः पुल्लिंगे सह तौते तं तौतान् तेन ताभ्यां तैः स्त्रीलिंगे साते ताः तां ते ताः तया ताभ्यां ताभिः नपुंसकलिंगे तत्ते तानि तत्ते तानि तेन ताभ्यां तैः इति भवति एतत् शब्दः पुल्लिंगे एषः एतौ एते एतम् एतौ एतान् एतेन एताभ्याम् एतैः इति भवति स्त्रीलिंगे एषा एते एताः एताम् एते एताः एतया एताभ्याम् एताभिः इति नपुंसकलिंगे एतत् एते एतानि एतत् एते एतानि एतेन एताभ्याम् एतैः इदं शब्दः पुल्लिंगे अयम् इमौ इमे इमम् इमौ इमान् अनेन आभ्याम् एभिः स्त्रीलिंगे इयम् इमे इमाः इमाम् इमे इमाः अनया आभ्याम् एभिः इति भवति इदम् इमे इमानि इदम् इमे इमानि अनया आभ्याम् एभिः इति इदं शब्दः भवति दिस इज व्हाट बेसिक इज वेरी मच इम्पोर्टेंट इफ यू नो द बेसिक वेरी वेल then making the kartruvacha into karmavacha is very easy. And one more basic thing you should know about the dhatus is that you should know both the forms of the dhatus, that is parasmaipadi and atmanepadi. Many of you know parasmaipadi very easily, all of you know pathati patataha pathanti pathasi patataha pathatha pathami patavaha pathamaha. Very easily all of you know this, there is no doubt. But atmanepadi dhatu, some of you know, some of you still need to learn. That's why this is the basic you must learn. What is that? Vardhate, vardhete, vardhante, vardhase, vardethe, vardadhve, vardhe, vardhavahe, vardhamahe. पुनरेकवारं वदामि वर्धते वर्धेते वर्धन्ते वर्धसे वर्धेथे वर्धद्वे वर्धे वर्धावहे वर्धामहे. Some of you, because of the refa, you may get confusion. Please learn labh dhatu. Labhate, labhete, labhante, labhase, labhethe, labhadve, labhe, labhavahe, labhamahe. This is the basic knowledge is very much needed to learn this kartruvacha and karmavacha. So if I tell you, it will be very easy to go on, but unless you don't have this kind of previous knowledge, it will be very difficult to do this one, is it? People see the only question. For every question there is a need of previous knowledge, that is very much essential. If you don't have the previous knowledge or the basic knowledge, it will be very difficult for you to learn this. If you are ready with the previous knowledge, now we can do it. Okay, shall we start one example? अत्र एतत् वयम् एकम् उदाहरणं पश्यामः. बालकः पाठं पठति. बालकः प्रथमा विभक्ति, it is changing to the balakena. पाठम द्वितीया विभक्ति, it is changed to the प्रथमा विभक्ति पाठः. पठति परस्मैपदी धातुः अस्ति. आत्मनेपदी पठ अधिकं कर्म वाच्ये पठ्यते इति भवति. आत्मनेपदी पठति पठ्यते. So like this, prathama vibhakti is changed to the tritiya vibhakti, dvitiya vibhakti karma pada is changed to the prathama vibhakti.
Is it clear? Now, one by one, we will change the Kartrupadam and we will learn how to change the Kartrupadam. Okay, are you ready? Now, Balakaha Patam Patati. This becomes Balakena Pataha Patyate. Now, Pratyush Pandey, Kavihi Patam Patati. Karmavache Parivarteto. Kavihi Patam Patati. कवेः हाँ. पाठं पठयते. See, once again I am telling you, Kartrupadam, you must change it to the Trutiya Vibhakti. Balakaha, it has become Balakena. I have changed only the first letter. Balakaha Patham Patati. There I made it Kavihi Patham Patati. Try once again. कवेः Hmm. पाठं पठति. कविहि कवि शब्दं न जानाति. कविहि कवि कवयः कविं कवि कवीन्. तृतीया विभक्ति एकवचने किं भवति? कवेः कविना कविना कविभ्यां कविभिः. So what should you change now? कविना पाठं पठ्यते. पाठः पठ्यते. पाठः पठ्यते. कविना पाठः पठ्यते. समीचीनम्. अभिमन्युः गुरुः पाठं पठति. कर्मवाच्ये किं भवति? गुरुना पाठः पठ्यते. उत्तमं. गुरुणा, गुरु शब्दस्य तृतीया विभक्ति गुरुणा इति भवति. आदर्शः पिता पाठं पठति. पिता पाठं पठति. पिता सर. हाँ. पिता पितरौ पितरः पितरं पितरौ पितॄन् पित्राण पित्रा. वेरी गुड. पित्रा पित्रा पाठः पठयते सर. पठ्यते. अतीव समीचीनम्. उत्तमम्. अमरः सीता पाठं पठति. सीतया पाठं पठ्यते. पुनः सीतया पाठं पठ्यते. पाठः पठ्यते. अतीव समीचीनं. पाठः. कार्तिक पाटिल पार्वती पाठं पठति. पार्वतेन पाठः पठ्यते. पार्वती इज लाइक नदी शब्दवत्. ईकारान्त स्त्रीलिंगे. पार्वती पाठं पठति. किं भवति? पार्वती नदी नद्यौ नद्यः नदीं नद्यौ नदीः. तृतीया विभक्ति एकवचने नद्या. So it will become पार्वत्या. पार्वत्या. समीचीनं. निखिलः माता पाठं पठति. माता पाठं पठति. मातया पाठः पठ्यते. This is a common mistake. All the boys do. मातृ ऋकारान्त शब्दः अस्ति. आकारान्त शब्दः नास्ति. लतया इज करेक्ट. मातया इज रॉन्ग. माता मातरौ मातरः मातरं मातरौ मातृः मात्रा. किं भवति? मात्रा पाठः पठ्यते इति भवति. अनन्तरं कः? साई ईश्वरः प्रीतिः पाठं पठति. What sir? प्रीतिः पाठं पठति. प्रीतिः इकारान्त स्त्रीलिंग. मतिः मति मतयः मतिं मति मतिः. प्रीत्या पाठं पठ्यते. प्रीत्या पाठः पठ्यते. समीचीनं. संकल्पः अहं पाठं पठामि. मया पाठं पठ्यते. मया पाठः पठ्यते. वेरी गुड. ब्यूटिफुल. शैलेशः त्वं पाठं पठसि.
त्वं पाठं पठसि। शैलेशः, त्वं पाठं पठसि नास्ति शैलेशः। कैन एनीबडी आंसर? त्वया पाठः पठ्यते। त्वया पाठः पठ्यते। वेरी गुड। एवम् अस्माभिः